अस्माकं प्रियाः महाविद्यालयीयाः संस्कृतबान्धवाः विश्वविद्यालयीयाश्च अस्माकं संस्कृतबान्धवाः भवतां विदितम् अस्ति एव यत् प्रतिवर्षे श्रावण मासस्य पूर्णिमायां तिथौ संस्कृतदिवसः सम्पूर्णेऽपि विश्वे आमन्यते। तदनुसारम् अस्मिन्नेऽपि वर्षे श्रावण शुक्ल पूर्णिमा तिथौ संस्कृतदिवसं सम्पूर्णेऽपि विश्वे सर्वैः मन्यते। तम् अधिकृत्य संस्कृत सप्ताह महोत्सवः पर्वरूपे सर्वैः भारतीयैः एकः उत्सवरूपे मन्यते। अस्मिन् वर्षे श्रावणमासस्य शुक्लपक्षस्य द्वादशी तिथितः भाद्रपदमासस्य कृष्णपक्षस्य तृतीया तिथिपर्यन्तम् अर्थात् अगस्त मासस्य 31 दिनांकतः सितंबर मासस्य 6 दिनांकं यावत् संस्कृत सप्ताह महोत्सवः सर्वैः आचर्यते। संस्कृतम् अस्माकं जीवनं भवेत् इति कामनया सर्वैः संस्कृतविद्भिः तथा च सर्वैः भारतीयैः संस्कृतम् अस्माकं जीवने सर्वांगरूपेण कथं भवेत् इति चिंता अवश्यमेव भविष्यति। तर्हि संस्कृते किम् अस्ति किं नास्ति अस्य विषयस्य प्रश्नः एव न आगच्छति। यतोहि यदि भारतवर्षमस्ति तर्हि भारतवर्षस्य या प्रतिष्ठा अस्ति सा प्रतिष्ठा द्वयोः निहिता अस्ति। एकं संस्कृतं द्वितीया च संस्कृतिः। अतएव उक्तिः अस्ति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। भारतस्य द्वे एव प्रतिष्ठे वर्तेते। एकं संस्कृतम् अस्ति, द्वितीया च संस्कृतिः अस्ति। संस्कृतिः सदैव संस्कृताश्रिता भवति भारतस्य, तथा च संस्कृतं सदैव संस्कृतेः परिपोषकः अस्ति। न केवलं संस्कृतम् एका भाषा अस्ति, अपितु संस्कृतम् अस्माकं सम्पूर्णेऽपि जीवने, भारतीयानां सम्पूर्णेऽपि जीवने जीवनपद्धतिः अस्ति। प्रातः कालात् आरभ्य रात्रिकाल शयनपर्यन्तं यदि कोऽपि भारतीयः अस्ति तर्हि सः संस्कृते एव जीवनं यापयति। केन प्रकारेण प्रातः जागरणं भवति, केन प्रकारेण मुखधावनं भवति, स्नानं केन प्रकारेण आचरितव्यं, भोजनं केन प्रकारेण आचरितव्यं, कदा कदा मौनव्रतम् आचरितव्यम्, अस्माकं संस्कृतिः कीदृशी अस्ति, वेशभूषा का अस्ति, एतत् सर्वं जीवने यद् आचरितमस्ति, प्रतिपलं यद् आचरणमस्ति
तत् संपूर्णम् आचरणम् अस्माकं भारतीयानां संस्कृते एव निहितमस्ति। संस्कृते श्रुति स्मृति द्वारा अस्माकं भारतीयानां जीवनचर्या प्रतिपलम् आचरितं भवति। यतो हि स्मृतौ तु सर्वेषां कृते निर्देशः जीवनचर्याणाम् अस्ति। वर्णाधारीकृत्य, आश्रमाधारीकृत्य, कार्यम् आधृत्य सर्वेषाम् अध्यापकानां कृते, सैनिकानां कृते, राज्ञां कृते सर्वेषां कृते आचरणं तस्मिन् निर्धारितमस्ति। अतएव उक्तिः विशेष्यते यत् संस्कृतं संस्कृतिश्चैव भारते हि विशेष्यते। अस्माकं या विशिष्ट परंपरा अस्ति सा परंपरा संस्कृतिवाहिका अस्ति, संस्कृति नैष्ठिका अस्ति, तथा च सा परंपरा संस्कृते नैव समागच्छति। यदि वयं संस्कृतं न जानीमः तर्हि अस्माकं शास्त्रे, अस्माकं श्रुतिषु, अस्माकं शास्त्रेषु, अस्माकं स्मृतिषु, अस्माकं धर्मग्रन्थेषु, अस्माकं पुराणग्रन्थेषु, अस्माकं दर्शनग्रन्थेषु किं किं प्रतिपादितमस्ति, किं किं तत्त्वं निहितमस्ति, एतत् सर्वं न ज्ञातुं शक्यते। एतेषां सर्वेषां ज्ञानम् आवश्यकमस्ति। अतः संस्कृतस्यापि ज्ञानम् आवश्यकमस्ति। भारतस्य प्रतिष्ठा यदि संस्कृते एव निहिता अस्ति, तथा वयं भारतीयाः तर्हि अवश्यमेव संस्कृतं पठामः इति संकल्पं संकल्पितव्यम् एव। संस्कृतस्य एतादृशी स्थिति भवेत्, अस्माकं स्वप्नः अस्ति यत् संस्कृतस्य एतादृशी स्थितिः अस्ति भवेत् यत् ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी, जयतु चिरं कल्याणी। केवलं संस्कृत भाषणं यदि भवति तर्हि संस्कृतस्य अभ्यासः भवति। संस्कृते यानि गूढतत्त्वानि निहितानि सन्ति, येषां तत्त्वानाम् आधृत्य अस्माकं शास्त्राणां ज्ञानस्य, विज्ञानस्य, परम्परयात्र विज्ञानस्य या चर्चा अस्ति, तेषां चर्चां कृत्वा तस्मिन् चर्चाद्वारा निर्मथ्य यन्नवनीतम् उत्पन्नं भवति, तेन नवनीतेन अस्माकं भारतीयानां कल्याणं भवति। तथा च भारतीयाः समेषां विश्वेषां कृते किमपि दातुमपि ज्ञानरूपेण शक्यते। संस्कृते साम्प्रतिकी सौहार्दस्य चर्चा अपि अस्ति। यथा सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। एतादृशी या चर्चा अस्ति, एतादृशः यः सन्देशः अस्ति, सः सन्देशः न कुत्रापि उपलभ्यते। तथा च संगच्छध्वं संवदध्वं संवो मनांसि जायतां देवाभागं यथा पूर्वे संजानाना उपासते। एतादृशः यः सन्देशः, सः सन्देशः न कुत्रापि उपलभ्यते संस्कृतम् अतिरिच्य। अतः यदि ईर्ष्यारहितः जीवनं, घृणारहितः जीवनं, क्रोधरहितः जीवनं यापयितुं यदि इच्छा अस्ति तर्हि संस्कृतम् अवश्यमेव पठनीयम्। संस्कृतस्य न केवलम् इदं महत्त्वमेव अस्ति, अपितु संस्कृतस्य अयं प्रभावः येन प्रभावेण मनुष्यः मानवजीवनं मानवीयमूल्यानां प्रति उत्तरदायित्वं निर्वहति। संस्कृते एका सूक्तिः प्राप्ता भवति, केयूराणि न भूषयन्ति पुरुषं हारान् चन्द्रोज्ज्वलाः
न स्नानं न विलेपनं न कुसुमं नालंकृता मूर्धजाः वाण्येका समलंकरोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणं वाग्भूषणं भूषणं। तर्हि अस्मिन् श्लोके वागेव भूषणं प्रतिपादितम्। अनेन इदं स्पष्टं भवति यत् वागेव यदि भूषणम् अस्ति तर्हि कथं वाक् अस्माकं संस्कृतं भवति, परिनिष्ठितं भवति, मधुरं भवति। अस्माकं वाक् केन प्रकारेण मधुरा भवितुं शक्यते। तर्हि बाल्यकाले एकं श्लोकं पठाम्यहं। व्याकरणं विना वाणी भोजनं लवणं विना ताम्बूलं विना राजा ब्राह्मणं तिलकं विना। एतेन विना एते पदार्थाः न शोभां ददाति। यतोहि वाणी विना व्याकरणं न शोभां आधत्ते। लवणं विना भोजनं न रुचिकरं प्रतिभाति। राजा ताम्बूलं विना न शोभते। ब्राह्मणस्य भालः तिलकं विना न सुन्दरं प्रतिभाति। तर्हि यदि व्याकरणं विना वाणी न शोभते, तथा च व्याकरणस्य ज्ञानं वाग्भूषणाय आवश्यकमेव अस्ति, तर्हि अयमेव उपायः यत् संस्कृतव्याकरणस्य पठनं पाठनं आवश्यकी रूपेण भवितव्यमेव। बान्धवाः, संस्कृत सप्ताहोत्सवावसरे अस्माकं संकल्पः भवेत् यत् प्रतिदिनं संस्कृतेन सम्भाषणं वयं कुर्मः। प्रतिदिनं संस्कृते एकपत्रं, पत्रद्वयं, पत्रत्रयं वा लेखनम् अवश्यमेव भविष्यति। तर्हि संस्कृत सप्ताहोत्सवावसरे संस्कृत संभाषणं कमपि विषयम् आधृत्य आशुभाषणं, संस्कृते गानस्य यः आधारः छन्दः, तेषां छन्दसां गानपरिचयः, स्तोत्रगानपरिचयः, संस्कृते या प्रहेलिकाः सन्ति तासां प्रहेलिकानामपि एकवारं वारद्वयं स्मरणम् अवश्यमेव क्रियते। संस्कृते यत् सामान्यज्ञानम् अस्ति तेषां स्मरणम् आचरितव्यम्। तथा च संस्कृतस्य का उपयोगिता अस्ति अस्मिन् विषये अपि अवश्यं चिन्तनं भवेत्। अस्माकम् इयं प्रार्थना अस्ति, अस्माकम् इदं निवेदनम् अस्ति यत् संस्कृते एव जीवनं यदि यापयन्ति सर्वे, तर्हि अवश्यमेव अस्माकं जीवनं संस्कृतनिष्ठं भूत्वा यः जीवनस्य महत् उत्तरदायित्वमस्ति, मौलिकं यत् कर्तव्यमस्ति तस्य बोधोऽपि भवति। तथा च सर्वेषां छात्राणां कृते विशेषनिवेदनमस्ति यत् संस्कृतम् अवश्यमेव पठनीयम्। संस्कृतम् एव एका ईदृशी भाषा अस्ति या भाषा मधुरा अस्ति, सरसा अस्ति, सरला अस्ति, तथा च दैवी वाक् अपि अस्ति। संस्कृतपठनेन न केवलं प्रत्यक्षलाभः भवति, अपितु परोक्षलाभोऽपि भवितुं शक्यते। महाभाष्येऽपि एतेषां बहुविधानां चर्चा अस्ति। अद्य अहं संस्कृतसप्ताहे किं किम् आचरितव्यं, तथा च संस्कृते किं किं निहितम् अस्ति, एतत् सर्वम् आधृत्य सूक्ष्मं व्याख्यानं ददामि। स्वः छन्दसां गानपरिचयः इति विषयम् आधृत्य पुनः एकवारं भवतां समेषाम् आगमिष्यामि। तावत्पर्यन्तं विरमामि, किन्तु निवेदनम् उपरि एकवारम् अवश्यमेव ध्यातव्यम् यत् ग्रामे ग्रामे नगरे नगरे
विलसतु संस्कृतवाणी सदने सदने जन जन वदने जयतु चिरं कल्याणी जयतु चिरं कल्याणी वंदे संस्कृत मातरम वंदे संस्कृत भाषा जयतु संस्कृतम जयतु भारतम।